प्रारंभ करें गुरु जी। हरि ओम आनो भद्राः कृतवो यन्तु विश्वतो दपदासो अपरितास उद्भिदाः देवानो जथा सदमिद्वृधि असन्नपरायो रक्षितारो दिवे दिवे देवानां भद्र सोमातिर्रेजो यतां देवाना गुंरतिरभिनो निवर्ततां देवाना गुं सख्यामोपासे देमा भयं देवान आयोः प्रतिरन्तु जीवसेतान् पूर्वाय निवेदाहु महे भयम् मित्रमदितिं दक्षमसरेधाम् अर्जमनं वरुणगुं सोममसवेना सरस्वतीनाः सुभगा मायस्करता तन्नोऽवतो मायो भुब्बातु भेखजन्तन्माता पृथ्वी तत्पिता द्योः गावानाः सोमसुतो मायो भुवस्तदस्विना शृणोतं धृष्णया यो वम् तमेशानं जगतस्तस्तु कस्पति धियञ्जिन्वमवसे होमहे भयम् कोखानो जथा वेदसामसद्वृद्धि उच्चितापायोरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातो प्रेखदशवा मारुतः कृष्णिर्मातरः सुभञ्जावानो विदधे भुजग्मयः अग्निर्जिह्वा मानवः सूरचक्षासो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणोयाम देवा भद्रं पश्ये माक्षाभिर्जतराः स्थिरैरङ्ग स्तुष्टो वाग्गुं सस्तनोभिर्व्यसे माहिदे वहितं जदायोः शतमिन्नो शरदो अन्ति देवायतरा नश्चकरा जरसन्तनो नाम उतरा सोज्जतरा पितरो भवन्ति मा रेखतायुर्गन्तो आदितिर्द्योरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पंच जना आदितिर्जातमदितिर्जनितवम् योः शान्तिरन्तरिक्षं शान्तिः पृथ्वी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे जतो यतः देहसे ततो नो अभयं कुरु सन्नः गुरु प्रजाभ्यो भयं नः पशुभ्यः शान्तिर्भवतु।